थोड़ा थोड़ा शंकर जी को चढ़ाते रहिए। आप लोग हाथ लगाए रहो। हरि ओम ओम पयः पृथिव्यां पय औषधीखु पयो दिव्यांतरिक्षे पयोधाः पयस्वतिः प्रदिशः सन्तु महिजाम्म। ओम पूर्वस्वः साम सा शिवाय नमः, सा परिवाराय नमः, सा परिकराय नमः। पयः स्नानं समर्पयामि। पयः स्नानान्ते अध दधि स्नानम्। हरि ओम मा ओम दधिक्राभ्यणो अकारिखं झुलोरसस्य वाजिनः सुरभिनो मुखाक प्राण आयुगुंखितारिखत। शाम सा शिवाय नमः, सा परिवाराय नमः, सा परिकराय नमः। दधि स्नानं समर्पयामि। दधि स्नानान्ते चढ़ा करके आगे बढ़ाते रहिए, सभी लोग चढ़ा देंगे। हरि ओम मा घृतम मिमक्षे घृतमस्य योने सिते घृतो घृतमवश्य धाम अनुखवधाम वह मादय स्वाहा। कृतं वृखं वक्ष हव्याम। श्री श्याम सदाशिवाय नमः, सा परिवाराय नमः, सा परिकराय नमः। ओम मधुपादारितायते मधुचरन्त सिन्धवः माधवीर्णः सन्तोषधीः मधुनक्तमुतोखसो मधुमत्पार्थिवगुं रजः मधुधौरस्तु न पिता मधुमानो वनस्पतिर्मधुमाओ अस्तु सूर्यः माधवीर्गावो भवन्तु नः। श्री श्याम सदाशिवाय नमः, सा परिवाराय नमः, सा परिकराय नमः। मधु स्नानं समर्पयामि। मधु स्नानान्ते शर्करा स्नानम्। ओम अपागुं रसमुदवयस गुं सूर्य संत गुं समाहितम्। अपागुं रसस्यं योरस्तम्भो गृह्णातमुपग्रहाय सिन्द्राय तुं दुष्टतमम्। श्री श्याम सदाशिवाय नमः, सा परिवाराय नमः, सा परिकराय नमः। शर्करा स्नानं समर्पयामि। शर्करा स्नानान्ते अध पंचामृत स्नानम्। ओम ओम पंचनद्यः सरस्वतीमपयन्ति स्रोतसः सरस्वती तु पंचधा सोदेशे भवसरित। पंचामृतं मया नीतं पयोदधिघृतं मधु शर्करा च समायुक्तम् स्नानार्थं प्रतिगृह्यताम्। श्री श्याम सदाशिवाय नमः, सा परिवाराय नमः, सा परिकराय नमः। पंचामृत स्नानं समर्पयामि। पंचामृत स्नानान्ते शुद्धोदक स्नानम। शुद्ध जल से उसके बाद में सभी लोग स्नान कराएं। ओम आपो हिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जुब्बः शिवतमोर्ष्य तस्य भाजयते हनः उस्तेरेव मातरः तस्मा अरङ्गमामवो यक्षक्षयाय जिन्वथ आपोजन यथा च नः। श्याम सदाशिवाय नमः, सा परिवाराय नमः, सा परिकराय नमः। अथ शुद्धोदक स्नानं समर्पयामि। शुद्धोदक स्नानान्ते एक एक निकाल करके शंकर जी को, गणेश जी को, एक वहाँ पीछे वरुण देवता को पकड़ा दीजिए। आप रहिए, पूजा आप लोग करते रहिए, ये लोग स्पर्श किए रहे बस। हरि ओम मा ओम सुजातो ज्योतिखः सह। एक कलश के पीछे और एक गणेश जी को, वहाँ तीनों जगह जो भी करेगा तीनों जगह। हरि ओम मा ओम सुजातो ज्योतिखः सह शर्म बरूथामास्तवस्वः वासो अग्ने विश्वरूपगुं संविश्वा विभावसु। वस्त्रोपवस्त्रं समर्पयामि। वस्त्रांते एकांग आचमनीयम जलम समर्पयामि। एक बार जल चढ़ाइए। चंदनम विलेपयामि। चंदन चढ़ाते हुए आगे बढ़ा देंगे, उधर चढ़ा देंगे लोग। ओम त्वां गंधर्वाय खनस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधि सोमो राजा विद्वान् क्षमादमुक्षद गंधर्वस्त्वा विश्ववसोः परिदधातो विश्वस्य रिष्टै जज्जमानस्य परधीरस्य रग्नरीड इड्डिदः मित्रवरुणोत्तरतः परिदधातु दुर्वेण धर्मणः विश्वस्य रिष्टै जज्जमानस्य परधीरस्य रग्नरीड इड्डिदः। गन्धद्वारां धुरादर्शां नित्यपुष्टां करीषणीं ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियं। चंदनं विलेपयामि। चंदनान्ते ओम प्रसदिया भस्माना ज्योनिमपश्च पृथिवीमग्ने सगुं सृजमात्रभिष्टवन् ज्योतिगमान पुनर। केवल शंकर जी को भस्म, केवल शंकर जी को चढ़ेगा। ओम प्रसदिया भस्माना ज्योनिमपश्च सवेमग्ने सगुं सृजमात्रभिष्टवन ज्योतिर्मान पढ़ाइए सभी लोग। ओम अक्षन्न मे मदंत हव प्रियाय धूखत स्तोखत स्वभानवो असुरश्रेष्ठ कुंकुमाक्ता सुशोभिता मया निवेदिता भक्त्या गृहाण परमेश्वर। अलंकारते अक्षतान समर्पयामि। अक्षतान्ते पुष्पम पुष्पमालाम। सभी लोग फूल चढ़ाएंगे, एक एक फूल सभी जगह। ओम ओखधेः प्रतिमोदधवं पुष्पवतेः प्रसुब्बरेः असवा इव सजतवरेर्विरुधः पार्ष्णवः माल्यादीन सुगंधेन मालित्यादीन वय प्रभो मया हृदान पुष्पाणि पूजार्थम कृपा। एक एक दूर्वा भगवान गणेश जी को, शंकर जी को एक एक, गणेश जी को, शंकर जी को एक एक। हाँ, बेलपत्राणि हितास्त्वं पूजार्थम गृहाण परमेश्वर। दूर्वांकुरान समर्पयामि। दूर्वांकुरान्ते बचा के रखिएगा, लास्ट में फिर चढ़ेगा। दूर्वांकुरान समर्पयामि। दूर्वांकुरान्ते बेलपत्रं त्रिगुणाकारं त्रिनेत्रं चादुधायुधं त्रिजन्म पाप संहारं बिल्वपत्राणि अर्पणं बिल्वपत्राणि समर्पयामि। सभी वहाँ। ओम सिन्धोरिव प्राध्वने सुघनाशवात प्रमीयः पतयन्ति जवाः घृतस्य धार अरुखो नवाजी कैव सिन्दूरं प्रतिगृह्यताम्। अबीर गुलाल सभी लोग चढ़ाएंगे। ओम अहिरिव प्रजयति बाहुं जायाहेतिं परिबाधमानः हस्तग्नो विश्वावायुनान् विद्वान् पुमान् पुमग्गुं संपरिपादु विश्वतः। हाँ, ओम अबीरं नाना प्रमल द्रव्याणि समर्पया शापरिकराय नमः। नाना प्रमल द्रव्याणि समर्पयामि। सुगंधित तैल इत्रं विलेपयामि। थोड़ा थोड़ा दे दीजिए, तोड़ के सभी चढ़ा देंगे। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धन आवाहित देवी देवताभ्यो नमः। इत्रान्ते बाबू इधर आओ, पंखा बंद करो यहाँ से। सब ऑफ कर दो बच्चों। वयं वयं दुर्वामः देवानामशिवनितमगुं सुस्नितमं प्रपृतमं दुष्टतमं देवहूतमं मा ब्राह्मणोऽस्य मुखमासीत् बाहो राजन्यः कृतः ऊरो तत्स्यद्वैश्यः प्रतिलग्शूद्रो अजायत वनस्पतेरसोदभूतो गण्ढाढ्यो गन्धोत्तमः आग्रेया सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपम् आग्रापयामि। आवाहित देवी देवताभ्यो नमः। दे दीजिए हमको, दे दीजिए, एक जगह कर दीजिए। हरि ओम मा चंद्रमा मनसो जात इदगुंहभिः प्रजननं मे अस्तु दशवीरगुं सर्वगणगुं सुस्थये आत्मसनि प्रजसनि पशुसनि लोकसन्यभयसनिः अग्निः प्रजां बाहुलां मे करोत्वन्नं पयोरेतो अस्मासु दत्तः। ॐ आरार्ति पार्थिवगुं रजः पितृप्रायधामभिः दिवः सदा गुंसि बृहति वितिष्ठद आत्वेखं वर्तते तमः। शार्जं चावर्त संयुक्तं मुनिना योजितं मया। दीपं गृहाण देवेश त्रैलोकतिमिरापहं भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहि मां निर्यात् घोरात् दीपो ज्योतिर्नमोऽस्तुते। धूपम् आग्रापयामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ भूर्भुवस्वः धूपम् आग्रापयामि। प्रत्यक्षदीपं संदर्शयामि। धूपान्ते दीपान्ते जलेन शीतलीकरणं। जल जाइए, जल जाके रख दीजिए। जलेन शीतली, थोड़ा हाथ धो लीजिए आप लोग। हस्तो प्रक्षाल्य। सामने रख दीजिए, बगल में वहाँ थाल में रख दीजिए। स्पर्श करा करके एक एक लो, एक एक बढ़ा दीजिए, एक वहाँ, एक राम जी को और दो यहाँ ऐसे चढ़ दे देंगे। हरि ओम मा ओम नाभ्या आसीदंतरिक्षगुं शेषलौर्द्यौहौ शमवर्तता पद्भ्यां भूमिर्दिशः। ॐ भूर्भुवस्वः अन्नपतेन स्यनोद्देहनमिवसुस्मिणः प्रपद्दातारं तारिख ऊर्जं नोद्देह द्विपदे संचतुपदे नैवेद्यं निवेदयामि। नैवेदान्ते पंचाचमनियम जलम 5 बार जल दिखा करके सामने उसी पात्र में गिरा दें। ओम प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। मध्ये मध्ये पानीयम उत्तरापोषणं जलं समर्पयामि। ऋतफलानि एक एक फल चढ़ा दीजिए सभी जगह एक एक। ओम जाहा फल निर्जाय फला अपुष्पाया च पुष्पिणीः बृहस्पति प्रशोस्तास्तानो मुञ्चन्त गुंहसः। इदं फलं मया देव स्थापितं पुरतस्तव तेन मे सफलावाप्तिर्भवे जन्मं जन्म। एक कलश के पास में। हाँ। ओम भूर्भुवस्वः इदं फलं मया देव स्थापितं पुरतस्तव तेन मे सफलावाप्तिर्भवे जन्मं जन्मनि। ऋतफलान् समर्पयामि। फलान्ते एकांग आचमनीयं जलं समर्पयामि। एक बार जल गिराइए। एकांग आचमनीयं जलं समर्पयामि। ओम भूर्भुवस्व आवाहित देवी देवताभ्यो नमः। हरि ओम ओम यत्पुरुषेण विखदेव वसन्तो शासीदाज्यङ्ग्रीष्महितमः शरद्धाभिः पूङ्गे फलं महादिव्यं नागवल्लयदलयुतं एलादिचूर्ण संयुक्तं तांबूलं प्रतिगृह्यताम्। एक लोग गणेश जी को चढ़ा दीजिए, एक लोग शंकर जी को यहाँ। ओम उत समासुद्रवतस्तुरन्यतः प्रणन्नवेरनवाद प्रगधिनः सेनस्य बद्धजतो अङ्कसम्परिदधिक्रव्यणासहोर्जातरितृतः स्वाहा। मुखवासार्थे ईलालमुखी सफलतांबूल पत्राणि समर्पयामि। ओम भूर्भुवस्वः श्री गणेशम्बिकाभ्यां नमः। अपापदे वरुणाय नमः। श्री सीतारामाभ्यां नमः। श्री श्याम सदाशिवाय नमः। सपरिवाराय नमः। सपरिकराय नमः। ओम भूर्भुवस्वः मुखवासार्थे ईलाल सफलतांबूल पत्राणि समर्पयामि। कृतायाः पूजायाः साधुगुणार्थे द्रव्यदक्षिणां। हाँ हो गया। हाँ सभी जगह दक्षिणा चढ़ा दीजिए सभी। ओम जदत्तं जदपारादानं जदपूर्तं जाश्च दक्षिणाः तादग्निर्वै स्वकर्मणः श्रुतिभ्येषु नो दधत। ओम हिरण्यगर्भः शमवतताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीं ध्यामुतैमं कस्मै देवाय हविखा विधेम। कृतायाः पूजायाः साद्गुणार्थे द्रव्यदक्षिणां समर्पयामि। आवाहित देवी देवताभ्यो नमः। दक्षिणान्ते हस्तेन परिक्रमाम। ओम भूर्भुवस्वः अत्र आवाहित प्रतिष्ठित सुभुजसाम सदाशिवाय नमः। सा परिवाराय नमः। सा परिकराय नमः। हाथ से परिक्रमा सभी लोग करेंगे। बायां हाथ नीचे दाहिना हाथ ऊपर करके 4 बार ऐसे। घुमाएंगे। ओम यानि कांच पापानि जन्मांतर्गतानि च तानि श्रमाणि विनश्यन्तु प्रदक्षिणां पदे पदे। हस्तेन परिक्रमां समर्पयामि। आवाहित देवी देवताभ्यो नमः। हस्तेन परिक्रमां समर्पयामि। सभी लोग हाथ में अक्षत फूल लेकर के भगवान से प्रार्थना करें, हमारे पूजन को स्वीकार करें। ॐ जजनेन जन्यमयजन्द देवास्तानि धर्माणि प्रथमान्यासन्नाते अनाकं महिमानः सचन्त्र यत्र पूर्वे साध्याः। ओम अरे बंदा हूँ शंभु भवानी के नंदन आनंद कंदन कंद पतिजे। अरे दीनन दायक रे देव सिद्धि के हे गण नायक मोपे पसीजे। बुद्धि के दाता गजानन आनन, बुद्धि के दाता गजानन आनन, मेरी कुबुद्धि सुबुद्धि करीजे। अरे मूसक के बड़े विनायक पूजा में आय के आशीष दीजे। मूसक वाहन छाड़े विनायक पूजा में आय के आशीष दीजे। हे वरुणाधिप ध्यान धरो जग में जल जीवन देवन हारे। अरे कीजे कृपा अवनी तल पे पशु मानव दानव हो ही सुखारे। सिंधु समेत लिए सरिता संग, सिंधु समेत लिए सरिता संग, दिव्य तरंग उमंग समारे। अरे जोरी के हाथ कहे यह दास पधारो यहाँ जलनाथ हमारे। जोरी के हाथ कहे यह दास पधारो यहाँ जलनाथ तो हमारे। अरे शीश पे गंगा है कंठ भुजंग है कोटि अनंग लजामने वाले। अरे हाथे त्रिशूल है नासक शूल वही डमरू के बजावन वाले। मृग छाल सुशोभित है कट पे, मृग छाल सुशोभित है कट पे, और भक्त की लाज बचावने वाले। शंकर की महिमा है अपार ये दानी बड़े हैं बड़े भोले भाले। शंकर की महिमा है अपार ये दानी बड़े हैं बड़े भोले भाले। आत्मा त्वाम गिरिजा मते सहचरा प्राणा शरीरम गृहम पूजा ते विषयोपभोगर्चना नेत्रा समाधि स्थिति संचारः पदयो प्रदक्षिण विधि स्तोत्राणि सर्वा गिरो याद्यत् कर्म करोमि तदखिलां शम्भोर्तवाराधनं शम्भोर्तवार्पूजनं करचरणकृतं वाक्कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितं अविहितं वा सर्वमेतच्छमस्व। जय जय करुणाब्धे श्री महादेव शंभो। ओम भूर्भुवः स्वः सदाशिवाय नमः, सपरिवाराय नमः, सपरिग्रहाय नमः। प्रार्थना पूर्वक चरण कमलेषु अनंत कोटि मंत्र पुष्पांजलिं समर्पयामि। नमस्करोमि प्रणित प्रणमामि। बोले शंकर भगवान की जय। सभी लोग चढ़ा करके प्रणाम कर ले। क्या हो रहा है भैया? एक लोग यहां रहा करो। थाली पीछे कर लीजिए, ये वाली थाली पीछे कर लीजिए। ये हल्का साउंड पीछे कर दिए, वो हटा दो, वो थाल पीछे कर दो बेटा। बस ठीक है। डाल के दे, इसमें भी और इनके वाले में भी, ठीक है। उसमें से निकाल करके रस निकाल करके डालते रहिएगा और बीच में बदल लीजिएगा थोड़ी थोड़ी देर, जब हाथ दर्द करेगा तो आप इनको पकड़ा दीजिएगा, थोड़ा पकड़ लीजिएगा, ठीक है। इसको पकड़ा लीजिए। दूध आप बीच में रख लीजिए, आप डालते रहिएगा दूध बीच में। गिलास, एक गिलास खाली करके लीजिए, एक से ए भैया गिलास जाओ ले आओ, दो गिलास और ले आओ, एक गिलास ले, नहीं, दो गिलास ले आओ, दो, ये नहीं स्टील का लेकर बढ़ के। ऐसे लगा तो सभी का आएगा ना बीच में। हाँ, ये आप बीच में आप डालते रहिएगा, इसको पकड़े रहो बीच बीच में, अगर दर्द करेगा तो पकड़ लीजिए बीच में हाथ में आप। हाँ, बस वो नहीं रहो। हरि ओम। हम जैसे करेंगे न्यास करना रहेगा। चलिए हरि ओम मनो ज्योतिर्जुखतामाजस्य बृहस्पतिर्निमन्दनो द्वरिचन्द्रगुं समिमन्दधातु विश्वदेवासह्यमादयन्ताम्। ओम प्रतिष्ठा ओम हृदयाय नमः। ओम अबोधग्निः समिधा जनानां प्रतधेनमिवायते मुखासम्माजवप्रवायामुजेहाना प्रवानवासुतेनाकमक्षा शीर्षे स्वाहा। ओम मूढानन्दिवो आरातिं पृथिव्या वैश्वानरमृत आजातमग्निं मा कविगुं समराजमते तुतिञ्जनानां सन्पात्रञ्जनयन्तु देवाः शिखाय वखत। ओम मर्माणि ते प्रमणाच्छादयामि सोमस्त्वा राजामृतेनानुस्तां मा उरोर्वरीयो वरुणकृणोतु जयन्तं देवा मदन्तु कवचाय हुम। ओम विश्वदक्षरुत विश्वतो मुखो विश्वतो बाहुरुत विसुत्पाता संबाहुव्यं धमति सम्पात्रे द्या भूमिजनियन्ते एकः न्यत्रत्यावश्च। ओम मानस्तोकेत्तनय माने आयुषमानो गोखुमानो सुवेगुरीरिखामानो वीरानुभामिनो वज्रभिस्मन्तः सदामितबाहवामहे अस्त्राय फट। अदध्यानं माम्। ओम गिरीशं गणेशं गले नीलवर्णं गवेन्द्रादिरूढं।